श्री गणेशाय नमः। गणेश अष्टोत्तर शतनाम स्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः। स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः। अग्निगर्वच्छिदीन्द्रश्री प्रदो वाणीप्रदोऽव्ययः। सर्वसिद्धिप्रदः सर्वतनयः सर्वरिप्रियः। सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः। शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः। द्वे मात्रेयी मुनिस्तुत्यो भक्तविघ्नविनाशनः। एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः। लम्बोदरः शूर्पकर्णो हरर्ब्रह्म विदुत्तमः। कालो गृहपतिः कामी सोमसूर्याग्निलोचनः। पाशाङ्कुशधरः चण्डो गुणातीतो निरञ्जनः। अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः। बीजपूरफलासक्तो वरदः शाश्वतः कृतिः। द्विजप्रियो वीतभयो गदिचक्रिक्षुचापधृत्। श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः। कुलाद्रिभेत्ता जटिलः कलिकालमशनाशनः। चन्द्रचूडामणिः कान्तः पापहारी समाहितः। आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः। शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः। ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः। प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः। रमार्चितो विधिर्नाग राजयज्ञोपवीतवान्। स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः। स्थूलतुण्डोत्कर्णीर्धीरो वागीशः सिद्धिदायकः। दूर्वा बिल्वप्रियोऽव्यक्तः मूर्तिरद्भुतमूर्तिमान्। शैलेन्द्रतनुजोत्सङ्गः खेलनोत्सुकमानसः। स्वलावण्यसुधासारो जितमन्मथविग्रहः। समस्तजगदाधारो मायी मूषकवाहनः। हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः। अष्टोत्तरशतैनेवं नाम्नां विघ्नेश्वरं विभुं। तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः। यः पूजयेत् अनेनैव भक्त्या सिद्धिविनायकम्। दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः। सर्वान् कामान् वाप्नोति सर्वविघ्नैः प्रमुच्यते। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः। स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः। अग्निगर्वच्छिदीन्द्रश्री प्रदो वाणीप्रदोऽव्ययः। सर्वसिद्धिप्रदः सर्वतनयः सर्वरिप्रियः। सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः। शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः। द्वे मात्रेयी मुनिस्तुत्यो
विनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरर्ब्रह्म विदुत्तमः कालो ग्रहपति कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृति द्विजप्रियो वीतभयो गदिचक्रिक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेत्तजटिलः कलिकालमसनासनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयंकर्ता सामघोषप्रियः परः स्थूलतुण्डोत्कर्णीर्धीरो वागीशः सिद्धिदायकः दूर्वा बिल्वप्रियोज्व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मतविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतैनेवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेत् अनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नैः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजोऽप्यः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदीन्द्रश्री प्रदो वाणीप्रदोऽव्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरिप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वे मात्रेयी मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरर्ब्रह्म विदुत्तमः कालो ग्रहपति कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृति द्विजप्रियो वीतभयो गदिचक्रिक्षुचापधृत्
श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेत्ता जटिलः कलिकालमसनासनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोत्कर्णीर्धीरो वागीशः सिद्धिदायकः दूर्वा बिल्वप्रियोज्व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतैनेवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेत् अनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नैः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजोऽप्यः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदीन्द्रश्री प्रदो वाणीप्रदोऽव्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरिप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वे मात्रेयी मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरर्ब्रह्म विदुत्तमः कालो गृहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरः चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदिचक्रिक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेत्ता जटिलः कलिकालमसनासनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग
राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोत्कर्णीर्धीरो वागीशः सिद्धिदायकः दूर्वा बिल्वप्रियोज्व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतैनेवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेत् अनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नैः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजोऽप्यः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदीन्द्रश्री प्रदो वाणीप्रदोऽव्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरिप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वे मात्रेयी मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरर्ब्रह्म विदुत्तमः कालो गृहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदिचक्रिक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेत्ता जटिलः कलिकालमसनासनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रह ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोत्कर्णीर्धीरो वागीशः सिद्धिदायकः दूर्वा बिल्वप्रियोज्व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः
अष्टोत्तरशतैनेवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेत् अनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नैः प्रमुच्यते। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजोऽप्यः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदीन्द्रश्री प्रदो वाणीप्रदोऽव्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरिप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वे मात्रेयी मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरर्ब्रह्म विदुत्तमः कालो गृहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरः चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदिचक्रिक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेत्ता जटिलः कलिकालमशनासनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोत्कर्णीर्धीरो वागीशः सिद्धिदायकः दूर्वा बिल्वप्रियोऽव्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतैनेवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेत् अनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नैः प्रमुच्यते।